ई-पी-जी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गान्धी परिसरस्य व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। परिभाषायां जातस्य बहिरङ्गस्य इत्यस्य किं प्रयोजनम्, इन्निसीनाम् आद्गुणः सवर्णदीर्घत्वात् इति वार्तिकविचारः, आङ्ग्रहणस्य चारितार्थ्य प्रदर्शनं, परिभाषायां कृते च तस्मिन् इति निवेशस्य प्रयोजनं, परिभाषायाः असत्वे प्रामाण्य प्रदर्शनम् इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वस्मिन् पाठे नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषायाः अर्थविवरणं कृतम्। अज्निष्ट अन्यानन्तर्य निमित्तके अंतरंगे कार्ये कर्तव्ये बहिरंगस्य बहिरंग प्रयुक्त असिद्धत्वं नास्ति इति। तथा अजानन्तर्य निमित्तकत्वम् अंतरंगशास्त्रस्यैव बहिरंगशास्त्रस्य नास्ति कदापि इत्यपि निरूपितम्। तदनन्तरं जातस्यैव बहिरंगस्य अनया परिभाषया असिद्धत्वं नास्ति इति बोध्यते। परिभाषायाः ज्ञापकं सत्वतकोरसिद्धः इति सूत्रस्थं तुग्रहणमेव न तु षत्वग्रहणम् इति सप्रमाणं पूर्वस्मिन् पाठे निरूपितम्। सम्प्रति परिभाषायां जातस्य बहिरंगस्य इत्यस्य किं प्रयोजनम् इति निरूप्यते। तत्र उदाहरणमस्ति अयजे इन्द्रम्। अत्र वाक्यसंस्कारपक्षः स्वीकर्तव्यः। कुत्र वाक्यसंस्कारपक्षः स्वीकर्तव्यः, कुत्र पदसंस्कारपक्षः स्वीकर्तव्यः इत्यत्र लक्ष्यानुसारी व्याख्यानमेव शरणम्। प्रकृते अत्र वाक्यसंस्कारपक्षः स्वीक्रियते। अयजे इति रूपम् एवं भवति। यजधातोः लङ्लकारे आत्मनेपदे उत्तमपुरुष एकवचने इट् प्रत्ययः यज इ इति भवति। लुङ् लङ् लुङ् षोडुदात्तः इत्यनेन धातोः अडागमः, कर्तरि शप् इत्यनेन शप् विकरणः। अयज इ इदानीम् आद्गुणः इत्यनेन गुणे अयजे इति रूपं भवति। इदानीम् अत्र वाक्यसंस्कारपक्षस्वीकारात् अयज इ इन्द्रम् इत्यस्ति। अयजे इति रूपं सर्वं निष्पन्नमिति न मन्तव्यम्। अयज इ इन्द्रम् इति स्थिते एवम् इन्द्रम् इत्यत्रापि इन्द्र अम् अमि पूर्वः इत्यनेन पूर्वरूपादिकं कृतं, परन्तु अत्र अस्माकं सम्बन्धः नास्ति इत्याशेन तन्न स्वीक्रियते। अयज इ इन्द्रम् इत्यवस्थायाम् यज इत्यत्र अन्ते अकारः अस्ति, अनन्तरं तस्य प्रत्ययः इकारः परत्वेन अस्ति। अतः आद्गुणः इत्यनेन गुणः प्राप्नोति। इ इन्द्रम् इत्यत्र सवर्णाच्परकत्वेन इकारस्य अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। तदानीं सवर्णदीर्घः बहिरङ्गः भवति, गुणः अन्तरङ्गः भवति। का गुणस्य अन्तरङ्गत्वं तत्र धातु प्रत्ययोः
कार्यं तदस्ति। पुनः सवर्णदीर्घनिमित्तापेक्षया पूर्वमस्ति गुणस्य निमित्तम्, अतः गुणकार्यम् अन्तरङ्गं भवति। सवर्णदीर्घकार्यं पदद्वयसम्बन्धी वर्णद्वयापेक्षत्वेन बहिरङ्गं भवति। अतः असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गे गुणे कर्तव्ये समकालप्राप्तस्य बहिरङ्गस्य सवर्णदीर्घस्य असिद्धत्वात् अत्र गुणः प्रवर्तते। गुणे सति अयजे इन्द्रम् इति रूपं भवति। यदि समकालबहिरङ्ग असिद्धत्वविषयेपि एषा परिभाषा यदि प्रवर्तेत तदानीम् अत्र अजनिष्ठ अन्यानन्तर्यनिमित्तके अन्तरङ्गे आद्गुणः इत्यनेन गुणे कर्तव्ये बहिरङ्गस्य सवर्णदीर्घस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं नास्ति इति बोधयति चेत् तदानीम् अत्र गुणः न भवति चेत् सवर्णदीर्घस्य असिद्धत्व अभावे गुणः न भवति। गुणः न भवति चेत् अयजे इन्द्रम् इति रूपं न सिद्ध्यति। अतः अयजे इन्द्रम् इति रूपसिद्धिः अस्याः परिभाषायाः समकालप्राप्तबहिरङ्गसिद्धत्वविषये न प्रवर्तते इति कथयामश्चेदेव संगच्छते। एवमेव धियति इति रूपसिद्धिरपि प्रयोजनं। तत्र धिधातुः अस्ति, अयं तुदादिगणे अस्ति। अस्य कर्तरि लटि प्रथमपुरुष एकवचने तिप्रत्यये धि ति इति स्थिते कर्तरि शपु इत्यनेन शप् प्राप्नोति। अस्य तुदादिगणे सत्वात् तुदादिभ्यः शः इत्यनेन शपं बाधित्वा शप्रत्ययः भवति। अयं शप्रत्ययः अपित् सार्वधातुकं भवति। तिंसित् सार्वधातुकम् इत्यनेन अस्य सार्वधातुकसंज्ञा अस्ति, परन्तु अपित् सार्वधातुकं ङिद्वत् स्यात् इति अस्य अयं प्रत्ययः ङित् भवति। अतः धी इत्यत्र सार्वधातुकार्धातुकयोः इत्यनेन गुणः न भवति। इदानीं धी आ ति इत्यवस्थायां तिप्रत्ययनिमित्तीकृत्य पुगन्तलघूपदस्य च इत्यनेन पुगन्तस्य लघूपदस्य च अङ्गस्य इकः गुणस्य सार्वधातुकार्धातुकयोः इत्यर्थकेन अत्र धि इति इत्यत्र विद्यमान इकारस्य गुणः प्राप्नोति। अनन्तरं शप्रत्ययस्य ङित्वात् अचिस्नुधातुब्रुवां योर्यङोङौ इत्यनेन स्नुप्रत्ययान्तस्य यवर्णोवर्णान्तस्य च धातोः भ्रू इत्यस्य च अङ्गस्य इयङोङौ स्तः अजादौ प्रत्यये इति इत्यर्थकेन अत्र इयङादेशः प्राप्नोति। एतयोः द्वयोः कार्ययोः युगपत् प्राप्तिः अस्ति। तदानीं किं कृतं? वस्तुतः बहिरङ्गस्य गुणस्य असिद्धत्वात् अत्र अन्तरङ्गत्वात् उवङादेशे धियति इयङादेशे धियति इति रूपं भवति इति निश्चितं। यदि समकालप्राप्त बहिरङ्गासिद्धत्वविषयेपि नाजानन्तर्ये बहिष्ठप्रक्लृप्तिः इति परिभाषायाः प्रवृत्तिः स्यात् तदानीम् अन्तरङ्गे इयङादेशे कर्तव्ये अजनिष्ठ अन्यानन्तरनिमित्तके अन्तरङ्गे इयङादेशे कर्तव्ये बहिरङ्गस्य गुणस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं नास्ति इति यदि बोधयति चेत् तदा इयङादेशे कर्तव्ये गुणस्य असिद्धत्वाभावे रूपं न स्यात्। अतएव इन्निशीनाम् आद्गुणः सवर्णदीर्घत्वात् इति वार्तिकं संगच्छते। अत्र वार्तिके सवर्णदीर्घत्वात् इत्यस्य ल्यब्लोपे पंचमी इति पंचमी, अतः सवर्णदीर्घं प्रबाध्य इत्यर्थः। इट् ङि सि प्रत्ययानां विषये सवर्णदीर्घं बाधित्वा
आद्गुणः इत्यनेन गुणः भवति इति अस्य वार्तिकस्य अर्थः। क्रमेण अस्य वार्तिकस्य यानि उदाहरणानि सन्ति तानि उदाहरणानि परिशीलयामः। अत्र इट् इति तिङ्प्रत्ययेषु उत्तमपुरुष एकवचनं यदस्ति तद्ग्राह्यम्। अयजे इन्द्रम्, अयजे इन्द्रम् इत्यत्र यजधातोः लङ्लकारे उत्तमपुरुष एकवचने अयजे इति रूपं भवति। तत्र धातोः अडागमः भवति, अनन्तरं शेप्रत्यये, अनन्तरं गुणे अयजे इति रूपं भवति। इदानीम् अत्रापि वाक्यसंस्कारपक्षे एव स्वीकर्तव्यः इति पूर्वमेव उपपादितम्। अतः अत्र अयज इ इन्द्रम् इत्यवस्थायाम् अत्र अयज इ इत्यत्र गुणः प्राप्नोति, इ इन्द्रम् इत्यत्र अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। तत्र परत्वात् सवर्णदीर्घं बाधित्वा, परत्वात् वस्तुतः गुण सवर्णदीर्घयोः उभयोः मध्ये सवर्णदीर्घः परः भवति, अतः परत्वात् सवर्णदीर्घः प्राप्नोति। सवर्णदीर्घे प्राप्ते सवर्णदीर्घं बाधित्वा गुणः प्रवर्तते इति अनेन वार्तिकेन बोध्यते। एवमेव ङि इत्यस्य उदाहरणमस्ति सर्वे इह। ङि इति सप्तमी विभक्ति एकवचनं। सर्व ङि नाम ङकारस्य इत्संज्ञा सर्व इ। इदानीम् आद्गुणः इत्यनेन गुणे सति सर्वे इति रूपं भवति। अत्रापि वाक्यसंस्कारपक्षे सर्व इ इह इति स्थिते सर्व इ इत्यत्र आद्गुणः इत्यनेन गुणः प्राप्नोति, इ इह इत्यत्र अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। अत्रापि इण्यसीनामाद्गुणः सवर्णदीर्घत्वात् इत्यनेन परत्वात् प्राप्त सवर्णदीर्घं बाधित्वा गुणः भवति, गुणे सति सर्वे इह इति रूपं भवति। तदनन्तरमस्ति सी। सर्वादिगणे पठितः सर्वशब्दः अत्र ग्राह्यः। तादृशस्य सर्वशब्दस्य प्रथमा विभक्तौ बहुवचने जस् प्रत्यये सर्वजस् इति स्थिते जसस्सी इत्यनेन अदन्तात् सर्वनाम्नः परस्य जशः सियादेशे सर्व सी शकारस्य इत्संज्ञायां सर्व लोपे सर्व इ आद्गुणः इत्यनेन गुणे सर्वे इति रूपं भवति। सर्वे इह इत्यत्र अत्रापि वाक्यसंस्कारपक्षे सर्व इ इह इति स्थिते सर्व इ इत्यत्र आद्गुणः इत्यनेन गुणः प्राप्नोति, इ इह इत्यत्र अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। गुणदीर्घयोः उभयोर्मध्ये यद्यपि सवर्णदीर्घः परः तथापि परत्वात् प्राप्त सवर्णदीर्घं बाधित्वा आद्गुणः इत्यनेन गुणे सति सर्वे इह इति रूपं भवति। यदि अस्याः परिभाषायाः समकालप्राप्तिविषयेपि प्रवृत्तिः स्यात् तदानीम् अत्र अनया परिभाषया अत्र अन्तरङ्गपरिभाषा निषिध्यते। इदानीं नाजानन्तर्ये बहिष्ठप्रक्लुप्तिः इति परिभाषायाः प्रवृत्तिः इति कथयामश्चेत् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः निषेध एव। तथा चेत् किं भवति, गुणस्य अन्तरङ्गत्वमेव भवति। तथा चेत् परत्वात् सवर्णदीर्घेण गुणस्य बाधः स्यात्, परत्वात् सवर्णदीर्घेण बाधः स्यात्। अतः समकालप्राप्त बहिरङ्गासिद्धत्वविषये इयं परिभाषा न प्रवर्तते इति। एवमेव अन्यदपि एकं वार्तिकमस्ति शचङन्तस्य अन्तरङ्गलक्षणत्वात् इति। श चङ् एतयोः प्रत्ययोः एतयोः विषये अन्तरङ्गलक्षणं कार्यं प्रवर्तते इति। अत्र उदाहरणमस्ति श इत्यस्य उदाहरणमस्ति, उदाहरणानि सन्ति
रियति धियति पियति इत्यादीनि तत्र री धातुः री गतौ इति धातुः अयमपि तुदादिगणे अस्ति तस्मात् कर्तरि लटि प्रथमपुरुष एकवचने तिप्रत्यये री आ ति इति स्थिते इदानीं शप्रत्ययः खलु अतः री इत्यस्य गुणः न भवति तिप्रत्ययनिमित्तीकृत्य अत्र पुगन्तलघुपदस्य च इचनेन री इत्यत्र विद्यमान इकारस्य गुणः प्राप्नोति शप्रत्ययनिमित्तीकृत्य री इत्यस्य इयङ् प्राप्नोति तदानीं यद्यपि अंतर्भूत निमित्तकत्वेन इयङ् अंतरङ्गः भवति ति प्रत्यय निमित्तकत्वेन गुणः बहिरङ्गः भवति तदानीं एतयोः उभयोः कार्ययोः समकाले प्राप्तिः अस्ति अतः अंतरङ्ग इयङादेशे कर्तव्ये बहिरङ्गस्य गुणस्य असिद्धत्वं नास्ति इति अज्निष्ट अन्यानन्तरे निमित्तके अंतरङ्गे इयङादेशे कर्तव्ये बहिरङ्गस्य गुणस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं नास्ति इति बोधयति चेत् तदानीं शचङन्तस्य अन्तरङ्गलक्षणत्वात् इति वार्तिकस्य अवसरः नास्ति अतः अनेन किं ज्ञायते इति चेत् एषा परिभाषा जातबहिरङ्गस्यैव असिद्धत्वं बोधयति समकालप्राप्तबहिरङ्गस्य असिद्धत्वं न बोधयति इति ज्ञायते अस्य द्वितीयम् उदाहरणमस्ति चेङ् इति विषये इदानीं परिशीलयामः चेङन्तस्य उदाहरणं प्रादुद्रुवतु प्राशुश्रुवतु इत्यादीनि तत्र प्रक्रिया एवमस्ति द्रुधातुः द्रुगतौ इति धातोः कर्तरि लुङ्लकारे प्रथमपुरुष एकवचने तिप्रत्ययः इतश्च इचनेन इकारलोपः द्रु तु लुङ् लङ् लुङ् ष्वडुदात्तः इचनेन धातोः अडागमः अडागमे अद्रु तु इति भवति इदानीं लुङि चृलुङि इचनेन चिलिप्रत्ययः चिलेः निश्रिदृश्रुभ्यः कर्तरि चेङ् इचनेन चेङ् चेङ् प्रत्ययः चेङ् प्रत्यये अकारः शिष्यते चेङि इचनेन धातोः द्वित्वं द्वित्वे सति आ द्रु द्रु आ तु इति भवति इदानीं अभ्यासकार्याणि हलादिशेषः इचनेन अभ्यासे हलादिशेषे सति आ दु द्रु आ तु इति स्थिते इदानीं अचिस्रुधातुब्रुवां योरियङोङौ इचनेन स्नुप्रत्ययान्तस्य यवर्णो वर्णान्तस्य च धातोः भुरु इत्यस्य च अङ्गस्य इयङोङौ स्तः अजादौ प्रत्यये इति बोधकेन प्रकृते अत्र उकारान्तधातुः अस्ति तस्य चेङ् अजादिप्रत्ययः परत्वेन अस्ति अतः उवङादेशे सति अदुद्रुवतु इति रूपं भवति प्र अदुद्रुवतु प्रादुद्रुवतु एवमेव प्राशुश्रुवतु अत्रापि अत्र अदुद्रु आतु इत्यवस्थायां तिप्रत्ययनिमित्तीकृत्य पुगन्तलघुपदस्य च इचनेन लघुपदगुणः प्राप्नोति चेङन्निमित्तीकृत्य उवङादेशः प्राप्नोति तदानीं यदि अनेन वार्तिकेन अत्र अन्तरङ्गत्वात् गुणः अन्तरङ्गत्वात् उवङादेशे सति प्रादुद्रुवतु इति रूपं साधितं परं यदि नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषा समकालप्राप्तबहिरङ्गासिद्धत्वेपि यदि प्रवर्तेत तदानीम् अन्तरङ्गे अजनिष्ठ अन्यानन्तरीनिमित्तके अन्तरङ्गे उवङादेशे कर्तव्ये बहिरङ्गस्य गुणस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं नास्ति इति बोधने वार्तिकस्य विरोधः स्यात् अतः इण्णिसीनामाद्गुणः सवर्णदीर्घत्वात् शचङन्तस्य अन्तरङ्गलक्षणत्वात् इति वार्तिकाभ्यां समकालप्राप्तविषये
अस्याः परिभाषायाः प्रवृत्तिः नास्ति इति ज्ञायते। जातबहिरङ्गविषये एव अस्याः परिभाषायाः प्रवृत्तिः इत्यत्र प्रवृत्तिः इति स्वीकारादेव ओमाङ्गोश्च इति सूत्रस्थम् आङ्ग्रहणं चरितार्थम्। पूर्वम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः समकालप्राप्तबहिरङ्गासिद्धत्वविषये आङ्ग्रहणं ज्ञापकम् इति उपपादितम्। इदानीं जातबहिरङ्गविषये एव अस्याः परिभाषायाः प्रवृत्तिः इति स्वीकारात् आङ्ग्रहणं चरितार्थम् इत्युच्यते। तत्र आङ्ग्रहणं किमर्थं कृतम् इति किञ्चित् परिशीलनीयं। शिव आ इहि अत्रापि वाक्यसंस्कारपक्षः स्वीकर्तव्यः। शिव आ इहि इहि इत्यत्र इण् गतौ इति धातोः लोट् लकारे मध्यमपुरुष एकवचनम्। इ सि इति भवति। सि इत्यस्य सेर्ह्यपि च इत्यनेन हि आदेशः भवति। हि आदेशे इ हि गुणः न भवति सेर्ह्यपि च इति कथनात्। अतः इदानीम् इहि इति जाते इदानीम् आङ् इत्युपसर्गयोगे आ शिवा आ इहि इति स्थितौ इदानीम् अत्र शिवा आ इत्यत्र सवर्णदीर्घः प्राप्नोति। आ इहि इत्यत्र आद्गुणः इत्यनेन गुणः प्राप्नोति। तदानीं गुणसवर्णदीर्घयोः उभयोः मध्ये सवर्णदीर्घः परः। अतः परत्वात् अत्र सवर्णदीर्घः प्राप्नोति। सवर्णदीर्घे सति किं भवति शिवा इहि इति प्राप्नोति। तादृशं परमपि सवर्णदीर्घं बाधित्वा अन्तरङ्गत्वात् गुणे वस्तुतः तत्र सवर्णदीर्घः प्राप्नोति। सवर्णदीर्घे अस्ति शिवा इति भवति। तदानीम् इहि गुणे सति शिवेहि इति रूपं भवति। परन्तु सवर्णदीर्घं बाधित्वा अन्तरङ्गत्वात् अत्र गुणः प्राप्नोति। गुणे सति किं भवति? आ इहि एहि इति भवति। शिव एहि। इदानीम् अत्र वृद्धिरेचि इत्यनेन वृद्धिः प्राप्नोति। तां वृद्धिं बाधित्वा अत्र पररूपमेव भवतु इत्येतदर्थम् आङ्ग्रहणं कृतम्। अत्र वृद्धिः वृद्धावपि शिव एहि इति जाते इदानीम् एकादेशस्य पूर्वान्तवद्भावेन आङ्त्वं स्वीकृत्य आङि परे ओमाङ्गोश्च इत्यनेन पररूपमेव भवति इति पररूपे शिवेहि इति रूपं भवति। यदि समकालप्राप्तविषयेपि इदानीम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः अनया परिभाषया निषेधे सति यतोहि मया पूर्वमेव उक्तं नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषा सञ्चारयति चेत् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः अप्रवृत्तिः परिभाषायाः निषेध इति मन्तव्यं। तथा चेत् अन्तरङ्गपरिभाषायाः निषेधे परत्वात् दीर्घे किं भवति? शिवा इहि। इदानीम् आद्गुणः इत्यनेन गुणे सति शिवेहि इति रूपं भवत्येव। अस्माकं तु शिवेहि इति रूपम् इष्टं। तच्च रूपं पररूपेण वा भवतु आद्गुणः इति गुणेन वा भवतु, परन्तु रूपं तु शिवेहि इति भवत्येव। एवं रीत्या शिवेहि इति रूपसिद्धौ तत्र कृतं आङ्ग्रहणं व्यर्थं स्यात्। अतः समकालप्राप्तविषये एषा परिभाषा न प्रवर्तते इति आङ्ग्रहणं ज्ञापयति। अस्तु, सूत्रकारेण आङ्ग्रहणं कृतं, सूत्रकारस्य सम्मतिः भवतु, भाष्यकारस्य तत्र सम्मतिः न स्यात् खलु इति चेत् यदि भाष्यकारस्य एतादृशः अभिप्रायः यदि समकालप्राप्तविषये अन्तरङ्गपरिभाषायाः नाजानन्तर्ये बहिष्टप्रक्लुप्तिः इति परिभाषया अन्तरङ्गपरिभाषायाः निषेधि इत्यभिप्रायश्चेत् तदानीं भाष्यकारेण आङ्ग्रहणं प्रत्याख्यानं
अकरिष्यत्, भाष्यकारः प्रत्याख्यानम् अकरिष्यत्। तथा अकरणेन अत्र विषये सुभाष्यकारस्यापि सम्मतिः नास्ति। अतः इयं परिभाषा समकालप्राप्त बहिरङ्गत्वविषये तु न प्रवर्तते इति निश्चीयते। इतः परं परिभाषायाः अर्थविषये किञ्चित् परिशीलयामः। पूर्वं तु परिभाषार्थः एवमुक्तः, अज्निष्ट अन्यानन्तरीयनिमित्तके अन्तरङ्गे कार्ये कर्तव्ये जातस्य बहिरङ्गस्य बहिरङ्गत्वप्रयुक्त असिद्धत्वं इति, असिद्धत्वं नास्ति इति। इदानीं तत्र किञ्चित् इतोपि अर्थः तत्र अपेक्षितः इति ग्रन्थकारः अभिप्रैति। अतः तदर्थम् इदानीं किं वदति इति चेत्, केवलम् एतावानेव अर्थः अस्याः परिभाषायाः अस्ति चेत् तदानीम् अक्षद्योः इत्यत्र पुनः दोष एव इत्युच्यते। तत्र कथम् इति इदानीं परिशीलयामः। इदानीम् अक्षद्युः इति क्विबन्तमस्ति। तत्र दिव् धातोः क्विप्रत्ययः कृतः, क्विप्रत्ययः सर्वलोपि गतः। अक्षद्दिव् इत्यवस्थायां तत्र वकारस्य च्वोस्सूडनुनासिके च इत्यनेन ऊठ् कृतम्। ऊठि सति अक्षदि उ इत्यवस्थायां इकोयण चीचनेन यणादेशे अस्ति अक्षद्यु इति रूपं जातं। तस्मात् कृदन्तत्वेन प्रातिपदिकसंज्ञायां सुप्रत्यये अक्षद्युः इति रूपं साधितं। तत्र पूर्वं किमुक्तम्, अक्षद्दिव् इत्यत्र वकारस्य छोस्सूडनुनासिके च इत्यनेन ऊठादेशः कृतः। अनन्तरम् इकोयण चीचनेन यणादेशे कर्तव्ये ऊठः बहिर्भूतक्विबनिमित्तकत्वेन असिद्धत्वे सति यणादेशः न प्राप्नोति इति आशङ्क्य असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः स्वीकारे तत्र यणादेशः न प्राप्नोति इत्याशङ्क्य इमां परिभाषां स्वीकृत्य अज्निष्ट अन्यानन्तरनिमित्तके अन्तरङ्गे यणादेशे कर्तव्ये बहिरङ्गस्य ऊठः असिद्धत्वं नास्ति। अतः अत्र अच्परकत्वात् यणादेशः भवत्येव इति यणादेशः साधितः। भवतु यणादेशः कृतः। तदनन्तरम् इदानीम् अक्षद्य उ यणादेश अनन्तरम् इदानीं लोपो व्योर्वलीचनेन वलिलोपः प्राप्नोति। वलिलोपः अन्तरङ्गः भवति। कथं वलिलोपः अन्तरङ्गः भवति इति चेत् क्विपः पूर्वं विद्यमान ऊट् निमित्तकत्वेन, क्विपः पूर्वं विद्यमान ऊट् निमित्तकत्वेन वलिलोपः अन्तरङ्गः भवति। अतः अन्तरङ्गे वलिलोपे कर्तव्ये बहिरङ्गस्य ऊठः असिद्धत्वे सति तदानीं वकारस्य स्थाने ऊठ् कृतः खलु, तदानीं वकारः अस्ति इति तत्र मन्तव्यं। तथा चेत् अक्षद्यु वु इति भवति। तथा चेत् इदानीं वल्परकत्वात् यकारस्य लोपो व्योर्वलि इत्यनेन लोपः प्राप्नोति। इदानीम् अनया परिभाषया अत्र किमपि वक्तुं न शक्यते। अतः एतादृश यलोपवारणार्थम् अपि अत्र परिभाषायाम् अर्थः किञ्चित् अधिकः वक्तव्यः। तत्र कारणं यावता विना अनुपपत्तिः तावत् सर्वं ज्ञाप्यते इति न्यायेन अत्र परिभाषार्थः एवं वर्ण्यते। अत्र परिभाषायां नाजानन्तर्ये बहिष्ठप्रक्लुप्तिः इति परिभाषार्थवर्णनवेलायां कृते च तस्मिन् इत्यपि निवेश्यते। निविश्य अचः अन्यानन्तर्यनिमित्तके अन्तरङ्गे कर्तव्ये कृते च तस्मिन् यदन्तरङ्गं प्राप्नोति तत्र च कर्तव्ये बहिरङ्गासिद्धत्वं न इति। प्रकृते किं जातम्, अज्निष्ट अन्यानन्तरनिमित्तके अन्तरङ्गे यणादेशे कर्तव्ये
बहिरंग असिद्धत्वं न। एवमेव तस्मिन् कृते पुनः यदन्तरंगं लोपो योर्वलीचनेन यलोपः प्राप्नोति तत्र च कर्तव्येपि बहिरंगासिद्धत्वं न इति कथनात् अत्र यलोपः वार्यते। एवं रीत्या परिभाषायाः निष्कृष्टः अर्थः अत्र ग्रन्थे वर्णितः। तदनन्तरम् एका शंका उदेति अस्माकं, वस्तुतः किमुच्यते, असिद्धं बहिरंगमन्तरंगे इति परिभाषया अंतरंगे कार्ये कर्तव्ये बहिरंगस्य असिद्धत्वम् उच्यते, बहिरंगशास्त्रस्य असिद्धत्वम् उच्यते। तच्च समकालप्राप्तो वा भवतु अथवा जात बहिरंगो वा भवतु। नाजानन्तर्ये बहिष्ठ प्रक्लुप्तिः इति परिभाषया किमुच्यते, अजनिष्ठ अन्यानन्तरे निमित्तके अंतरंगे कार्ये कर्तव्ये बहिरंगस्य असिद्धत्वं न इत्युच्यते। अतः यत्र यत्र नाजानन्तर्ये बहिष्ठ प्रक्लुप्तिः इति परिभाषायाः प्रवृत्तिः अस्ति इति चिन्तयामः, तादृशस्थलेषु असिद्धं बहिरंगमन्तरंगे इति परिभाषायाः अनित्यत्वम् इति कथयामः। यथा इदानीं षट्पदकोरसिद्धाः इत्यादि स्थलेषु तत्र नाजानन्तरी परिभाषा ज्ञापिता तुग्रहणेन असिद्धं बहिरंगमन्तरंगे इति परिभाषायाः अनित्यत्वं ज्ञापयामः। तथा चेत् पूर्वोक्तेषु स्थलेषु सर्वत्र दोषवारणसम्भवेन पृथक् एषा परिभाषा न कर्तव्या खलु, परिभाषायाः अवसर एव नास्ति खलु। असिद्धं बहिरंगमन्तरंगे इति परिभाषायाः अनित्यत्वेनैव सर्वेषु लक्ष्येषु सिद्धिः भवत्येव इति चेत् उच्यते। एषा परिभाषा स्वीकर्तव्यैव, अवश्यम् एषा परिभाषा अङ्गीकर्तव्या। असिद्धं बहिरंगमन्तरंगे इति परिभाषायाः अनित्यत्वेन अत्र सिद्ध्यति इति अनित्यत्वं ज्ञापयितुं शक्यते। अनित्यत्वादेव नाजानन्तर्ये बहिष्ठ प्रक्लुप्तिः इति परिभाषायाः अर्थः सिद्ध्यति इति चिन्तयितुं न शक्यते इति ग्रन्थकारः वदति। अत्र च प्रमाणं किम् इति चेत् न लोपः सुप्स्वरसंज्ञातुग्विधिषु कृति इति सूत्रस्थं कृतितुग्रहणमेव ज्ञापकम्। न लोपः सुप्स्वरसंज्ञातुग्विधिषु कृति इति सूत्रे कृतितुग्रहणं किमर्थं कृतम् इति चेत् वृत्रहभ्याम् इत्यत्र वृत्रं हन्ति इत्यर्थे वृत्रोपपदात् कर्मण्युपपदे हनधातोः ब्रह्मभ्रूणवृत्रेषु क्विपु इत्यनेन क्विप्रत्ययः, क्विप्रत्यये सति वृत्रहन् इति शब्दः भवति। इदानीं तस्य तृतीय द्विवचने भ्यां प्रत्यये वृत्रहन् भ्याम् इति स्थिते भ्यां प्रत्ययः हलादिप्रत्ययः। अतः हलादिप्रत्ययपरकत्वात् स्वादिष्वसर्वनामस्थाने इत्यनेन पदसंज्ञा अस्ति वृत्रहन् इत्यस्य। पदसंज्ञायाः सत्वात् अत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपे वृत्रहभ्याम् इति रूपं भवति। सम्प्रति शङ्का, वृत्रहभ्याम् इत्यवस्थायाम् इदानीं वृत्रहन् इति यदा प्रातिपदिकम् आसीत् तदानीं तस्मात् क्विप्रत्ययः पूर्वं कृतः खलु। अतः क्विपं प्रत्ययलक्षणेन आनयामश्चेत् इदानीं ह्रस्वान्तः वृत्रः इत्यस्ति, अतः ह्रस्वस्य पितिकृतितुकु इत्यनेन तुगागमः प्राप्नोति। प्राप्ते तत्र तुगागमवारणार्थं न लोपः सुप्स्वरसंज्ञातुग्विधिषु कृति इति सूत्रे तुग्रहणं कृतं। सुविधौ स्वरविधौ संज्ञाविधौ कृतिदिग्विधौ न लोपः असिद्धः भवति। न लोपस्य असिद्धत्वं नाम नकारः पुनः तत्र अस्ति इति भाति, तथा चेत् ह्रस्वान्तत्वं नास्ति। ह्रस्वान्तत्वाभावात् तुगागमः वार्यते इत्युक्तं। यदि असिद्धं बहिरंगमन्तरंगे इति परिभाषया अत्र वारयितुं शक्येत। कथम् इति चेत् अंतरंगे ह्रस्वस्य पितिकृतितुकु इत्यनेन तुगागमे कर्तव्ये बहिर्भूत भ्यां निमित्तकत्वेन अत्र न लोपः बहिरंगः भवति। अतः
अंतरंगे तुगागमे कर्तव्ये बहिरंगस्य नलोपस्य असिद्धत्वादेव तत्र तुगागमः वारयितुं शक्यते। एवं रीत्या वारणसंभवे कृतितुग्रहणं व्यर्थम्। तद्व्यर्थीभूय अत्र एवं ज्ञापयति नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषा अस्ति। परिभाषायाः सत्वात् किं भवति? अजनिष्ठ अन्यानन्तरिनिमित्तके अंतरंगे तुगागमे कर्तव्ये बहिरंगस्य नलोपस्य बहिरंगत्वप्रयुक्ता सिद्धत्वं नास्ति। असिद्धत्वं नास्ति चेत् तत्र इदानीं ह्रस्वान्तत्वम् अस्ति। ह्रस्वान्तत्वात् तुगागमे प्राप्ते तद्वारणार्थं तुग्रहणं चरितार्थम्। यदि नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषा नास्ति इति ये वदन्ति तैः किं वक्तव्यम्? अन्तरङ्गपरिभाषायाः अनित्यत्वं वक्तव्यम्। अन्तरङ्गपरिभाषायाः अनित्यत्वं वक्तव्यमिति चेत् अन्तरङ्गपरिभाषायाः अनित्यत्वम् इति चेत् केन कारणेन अन्तरङ्गपरिभाषा अत्र न प्रवर्तते इति कश्चित् पृच्छति चेत् समाधानं वक्तुम् अस्माकं सविधे किमपि नास्ति। अतः एषा परिभाषा स्वीकर्तव्या। एषा परिभाषा अस्ति चेत् अत्र अनया परिभाषया अत्र अजनिष्ठान्यानन्तरनिमित्तके अंतरंगे तुगागमे कर्तव्ये बहिरंगस्य नलोपस्य असिद्धत्वं नास्ति इति निश्चयेन वक्तुं शक्यते। अन्यथा अनित्यत्वात् अत्र अन्तरङ्गपरिभाषा न प्रवर्तते इति कथयामश्चेत् तर्हि सर्वत्र अनित्यत्वात् न प्रवर्तते इति कथयामश्चेत् कुत्र परिभाषायाः प्रवृत्तिः, कुत्र प्रवर्तते परिभाषा इति कश्चित् पृच्छति चेत् अस्माकं सविधे उत्तरं न भवति। अतः तदर्थम् एषा परिभाषा अवश्यम् अङ्गीकर्तव्या। एवं सति इदानीं ह्रस्वस्य पितिकृतितुकु इत्यत्र किञ्चित् भाष्यं वयं परिशीलयामः। तत्र नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषायाः स्वीकारे ह्रस्वस्य पितिकृतितुकु इति सूत्रभाष्यविरोधः प्रसज्यते इति। तत्र इह तर्हि ग्रामणिपुत्रः सेनानिपुत्रः इत्यत्र इको ह्रस्वोऽज्ञोगालवस्य इति ह्रस्वत्वे कृते तुक् प्राप्नोति इति आशंका कृता। ग्रामणिपुत्रादिषु तर्हि प्राप्नोति प्राप्तिः किं कारणं? बहिरंगलक्षणत्वादेव इति तत्र भाष्यं। यदि ग्रामणिपुत्रः सेनानिपुत्रः इत्यादौ इको ह्रस्वोऽज्ञोगालवस्य इति सूत्रेण ह्रस्वत्वे कृते ह्रस्वस्य प्रतिकृततुकु इति सूत्रेण प्राप्तं तुकं वारयितुम् असिद्धं बहिरंगमन्तरंगे इति परिभाषा स्वीकृता। उत्तरपदनिमित्तकत्वेन ह्रस्वस्य बहिरंगत्वेन असिद्धत्वं प्रतिपाद्य तत्र ह्रस्वाभावात् तुग् न भवति इति तुग् वादितः। यदि नाजानन्तर्य परिभाषा स्यात् तदा अजनिष्ठ अन्यानन्तर्य निमित्तके अंतरंगे तुगागमे कर्तव्ये बहिरंगस्य ह्रस्वस्य असिद्धत्व अभाव बोधनं तस्य असिद्धत्व कथनं च असंगतं स्यात्। अनेन ज्ञायते इयं परिभाषा भाष्यकाराणां दृष्टिपथे नास्ति इति। एवं ह्रस्वस्य पितिकृतितुकु इति सूत्रभाष्य विचारः वर्तते। परिभाषायाः आरम्भे अक्षद्यूः इत्यादौ दोषमाशंक्य तद्वारणाय नाजानन्तर्य परिभाषा स्वीकृता। नाजानन्तर्य परिभाषायाः षट्पदकोरसिद्धः इति सूत्रस्थं तुग्रहणं ज्ञापकम् इत्यपि प्रतिपादितम्। परिभाषायाः प्रयोजनत्वेन अक्षद्यूः इति रूपसिद्धिः। एवमेव अयजे इन्द्रं पट्व्या मृद्व्या इत्यादिषु अस्याः अप्रवृत्त्यर्थं जातबहिरंगा सिद्धत्व विषये एव नाजानन्तर्ये बहिष्वप्रक्लुप्तिः
इति परिभाषा प्रवर्तते इति महता ग्रन्थेन भवता निरूपितं खलु। तर्हि इदानीं न जानन्तर्ये बहिष्ठो प्रक्लुप्तिः इति परिभाषायाः प्रयोजनान्यपि सन्ति, ज्ञापकमप्यस्ति, रूपसिद्धिरप्यस्ति। तर्हि किमर्थम् एषा परिभाषा नास्ति इति चेत् उच्यते भाष्यविरुद्ध तादृशज्ञापकानां कल्पनापेक्षया अन्तरङ्गपरिभाषायाः अनित्यत्वकल्पनमेव न्याय्यम् इति। अतः एषा परिभाषा महता आयासेन अस्याः परिभाषायाः ज्ञापकत्वकथनं तथा भाष्यसम्मतं नास्ति इति ग्रन्थकर्तुः आशयः। परिभाषायाः असत्वे प्रामाण्यमपि प्रदर्श्यते। अस्याः परिभाषायाः अस्वीकारादेव अचः परस्मिन् पूर्वविधौ इति सूत्रस्थं भाष्यं सङ्गच्छते। तत्र हि पट्व्या इत्यत्र पटु इ आ इत्यवस्थायां पटुशब्दस्य ओतोगुणवचनात् इत्यनेन ङीष् सति पटु इ इत्यस्ति। तस्मात् तृतीया विभक्ति एकवचने टा प्रत्यये पटु इ आ इति स्थिते अत्र पटु इ इत्यत्र एकः यणादेशः प्राप्नोति, इ आ इत्यत्र अपरः यणादेशः प्राप्नोति। तदानीम् अत्र परयणादेशः बहिरङ्गः, पूर्वयणादेशः अन्तरङ्गः इत्युक्त्वा परयणादेशस्य बहिरङ्गत्वेन असिद्धत्वात् पूर्वयणादेशः साधितः। अतः प्रथमं पूर्वयणादेशः भवति, तदनन्तरं परयणादेशे पट्व्या इति रूपं भवति। यद्येषा परिभाषा स्यात् तदा अज्निष्ट अन्यानन्तर्यनिमित्तके अन्तरङ्गे पूर्वयणादेशे कर्तव्ये बहिरङ्गस्य परयणादेशस्य असिद्धत्व अभावबोधनेन तस्य अन्तरङ्गपरिभाषया असिद्धत्वकथनम् असङ्गतं स्यात्। अतः अनेन भाष्येण ज्ञायते एषा परिभाषा नास्ति इति। एषा परिभाषा नास्ति इति भवान् वदति, परन्तु विप्रतिषेधे परं कार्यम् इति सूत्रे भाष्ये अस्याः परिभाषायाः उल्लेखः अस्ति भो। तर्हि इदानीम् एषा परिभाषा भाष्ये नास्ति इति कथं वक्तुं शक्यते? एषा परिभाषा अस्याः परिभाषायाः असत्वम् इति कथं वक्तुं शक्यते इति चेत् सत्यं भो। विप्रतिषेधे परं कार्यम् इति सूत्रे एषा परिभाषा अस्ति, परं यदा यदा अस्याः परिभाषायाः अवसरः तदा पुनः क्वापि एषा परिभाषा नोल्लिखिता। यदि भाष्यकाराणां सम्मतिः परिभाषा विषये अस्ति चेत् तां परिभाषाम् असकृत् भाष्यकारः स्मारयति सति सन्दर्भे, परन्तु अस्याः परिभाषायाः अन्तरङ्गपरिभाषायाः अनित्यत्वेन अस्याः परिभाषायाः गतार्थता वक्तुं शक्यते इति ग्रन्थकारः अभिप्रैति। तत्र भाष्ये एवमस्ति, सम्प्रसारणाच्च इति सूत्रे भाष्ये यान्यस्याः परिभाषायाः प्रयोजनानि तदर्थम् एषा वक्तव्या प्रतिविधेयं दोषेषु इति। तत्र भाष्यकाराणाम् आशयः इत्थमस्ति, असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा शास्त्रसम्मता अस्ति। अस्याः परिभाषायाः बहूनि प्रयोजनानि सन्ति, अतः अवश्यं सा परिभाषा स्वीकर्तव्या। क्वचित् स्थलेषु दोषाः सन्ति, दोषाः सन्ति इति मत्वा सुतरां परिभाषायाः अस्वीकारः न कार्यः। यत्र दोषाः सन्ति तत्र प्रतिविधानं कर्तव्यम् इति तेषाम् आशयः। अत्र प्रतिविधेयम् इति एकवचनेन सर्वेषां दोषाणाम् एकेनैव परिहारः कर्तव्यः इति भाष्यकाराणां निगूढाशयः।
तच्च परिभाषायाः अनित्यत्वं चेत् एक एव परिहारः। यदि पृथक् पृथक् वचनानि न जानन्तर्ये बहिष्वप्रक्लुप्तिः अंतरंगानपि विधीन् बहिरंगो लुग्बाधते अंतरंगानपि विधीन् बहिरंगो ल्यब्बाधते पूर्वोत्तर निमित्त कार्यात् पूर्वम् अंतरंगोपि एकादेशो न वारणादांगं बलीयः इति पृथक् पृथक् परिभाषाः आरभ्येरन् तदा एकः परिहारः नोक्तः इति एकवचनं प्रतिविधेयम् इति एकवचनम् अनुपपन्नं स्यात्। तेन भाष्येण एषा परिभाषा पृथक् नापेक्षिता इति ध्वन्यते। अतः नाजानन्तर्ये बहिष्वप्रक्लुप्तिः इति परिभाषा भाष्यसम्मता नास्ति। असिद्धं बहिरंगमन्तरंगे इति परिभाषायाः अनित्यत्वेनैव एषा परिभाषा सिद्ध्यति। परं कुत्र असिद्धं बहिरंगमन्तरंगे इति परिभाषा न प्रवर्तते इति ज्ञानमस्माकम् आवश्यकं चेत् तदानीम् अस्याः परिभाषायाः अवसरः अस्ति इति ग्रन्थकर्तुः आशयः।